सर्वविद्याप्रकाशाय सर्वकामप्रदाय भवभन्धविमोचनाय सर्वपल्लवस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा सर्वविद्याप्रकाशाय सर्वकामम् प्रदाय भववन्नवेमोचनाय सर्वपल्लवस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा सर्व ये स्वाहा सर्वविद्याप्रकाशाय सर्वकामप्रदाय भवभविमोचनाय सर्वपल्लवस्वरूपाय महाविद्याय शाय सर्वकामप्रदाय भवभन्धविमोचनाय सर्वपल्लवस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा सर्वविद्याप्रकाशाय सर्वकामप्रदाय भव पतये स्वाहा सर्वविद्याप्रकाय सर्वकामप्रदाय भवभन्धविमोचनाय सर्वपल्लवस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा सर्व विद्याप्रकाशाय सर्वकामं प्रदाय भगवद्विमोचनाय सर्वपल्लवस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा सर्वविद्याप्रकाशाय सर्व पतये स्वाहा सर्वविद्याप्रकाशाय सर्वकामप्रदाय भवभन्धविमोचनाय सर्व प्रकाशाय सर्वकामप्रदाय भ महाविद्याय घं गणपतये स्वाहा सर्वविद्याप्रकाशाय सर्वकामप्रदाय भवभन्धविमोचन विद्याप्रकाशाय सर्वकामं प्रदाय भवभविमोचनाय सर्वपल्लवस्वरूपाय मा विद्याय गङ्गणपतये स्वाहा सर्वविद्याप्रकाशाय सर्वकामं प्रदाय भवभविमोच य सर्वपल्लवस्वरूपाय महाविद्याय धतये स्वाहा सर्वविद्याप्रकाशाय सर्वकामप्रदाय भवभन्धविमोचनाय प्रकाशाय सर्वकामप्रदाय भवबन्धविमोचनाय सर्वपल्लवस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा सर्वविद्याप्रकाशाय सर्वकामप्रदाय भवबन्धविमो विद्याय गणपतये स्वाहा सर्वविद्याप्रकाशाय सर्वकामप्रदाय भवभन्धविमोचनाय विद्याप्रकाशाय प्रकाशाय सर्वकामं प्रदाय भवन्तविमोचनाय सर्वपल्लवस्वरूपाय मां विद्याय गङ्गणपतये स्वाहा सर्वविद्याप्रकाशाय प्रकाशाय सर्व तये स्वाहा सर्वविद्याप्रकाशाय सर्वकामप्रदाय भवभन्धविमोचनाय ङ्गणपतये स्वाहा सर्वविद्याप्रकाशाय सर्वकामप्रदाय भवभविमोचनाय सर्वपल्लवस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा सर्वविद्याप्रकाशाय सर्वकामप्रदाय भवविमोचनाय सर्वविद्याप्रकाशाय सर्वकामप्रदाय भवबन्दविमोचनाय सर्वपल्लवस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा सर्वविद्याप्रकाशाय सर्वकामप्रदाय भव विमोचनाय सर्वपल्लस्वरूपाय महाविद्याय गणपतये स्वाहा सर्वविद्याप्रकाशाय सर्वकामप्रदा हाविद्याय गङ्गणपतये स्वाहा सर्वविद्याप्रकाशाय सर्वकामप्रदाय भवभविमोचनाय सर्वपल्लवस्वरूपाय महाविद्याय गं गणपतये स्वाहा सर्वविद्याप्रकाशाय सर्वकामप्रदाय भवभविमोचनाय सर्वपल्लस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा सर्वविद्याप्रकाशाय सर्वकामम् य भवबन्धविमोचनाय सर्वपल्लवस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा सर्वविद्याप्रकाशाय सर्वकामप्रदाय भवबन्धविमोचनाय सर्व महाविद्याय गणपतये स्वाहा सर्वविद्याप्रकाशाय सर्वकामप्रदाय भवभन्धविमोचनाय सर्वपल्लवस्वरूपाय मा सर्वविद्याप्रकाशाय सर्वकामं प्रदाय